अत्र शक्तिविषये ईश्वरेच्छाशक्तिः स एव सम्बन्धः इति नैयायिकैः उक्तं। वैयाकरणैः तु शक्तिः वाच्यवाचकभावः सम्बन्धः तादात्म्यम् इति शक्तेः पृथक् तादात्म्य सम्बन्धः वर्तते इत्युक्तं। तद्बोधनाय उपकारस्य यत्र अस्ति अर्थस्तत्र अनुगम्यते, धर्मः तत्र अनुगम्यते इति हरिकारिकापि उक्ता। तदनन्तरम् एतादृशसम्बन्धस्य कीदृशं प्राधान्यमस्ति इति विचार्यते। पूर्वोक्तस्य सम्बन्धस्य कीदृशं प्राधान्यमस्ति इत्युच्यते। शक्तीनामप्यसौ शक्तिः गुणानामप्यसौ गुणाः इत्यनेन शक्तीनामपि असौ शक्तिः, असौ सम्बन्धः शक्तीनामपि शक्तिः भवति। तत्र द्वितीयशक्तिशब्दस्य शक्तिनियामकत्वम् अर्थः, तथा च सम्बन्धः शक्तिना शक्तिः भवति इत्युक्तौ सम्बन्धः शक्तिनियामकः भवति इत्यर्थः। एवं गुणानामपि असौ गुणः, असौ सम्बन्धः गुणानामपि गुणः। तत्र द्वितीयस्य गुणशब्दस्य द्रव्य आश्रितत्वनियामक इत्यर्थः। द्वितीयस्य गुणशब्दस्य द्रव्य आश्रितत्वनियामकः इत्यर्थः। नीलो खडः इत्युच्यते। नीलत्वं खडे समवायसम्बन्धेन वर्तते। तत्र समवायः सम्बन्धः, सः समवायसम्बन्धः कस्य नियामको भवति? नीलत्वादि गुणाः द्रव्याश्रयाः एव भवन्ति। गुणस्य गुणरूपेण स्थातुं न शक्यते, द्रव्याश्रयत्वम् एव भवति इति बोधकं भवति, इति नियामकं भवति इति। अनन्तरं पूर्वोक्तः सम्बन्धः वा शक्तिः च पदेषु इव वाक्येष्वपि वर्तते इति प्रतिपाद्यते। सम्बन्धः पदेषु इव वाक्येष्वपि वर्तते इति। स सम्बन्धः पदे शब्दे च पदे वाक्ये च तदाह न्यायभाष्यकारः समयज्ञानार्थं चेदं पदलक्षणायाः वाचो अन्वाख्यानं व्याकरणं, वाक्यलक्षणायाः वाचो अन्वाख्यानम् इति। तत्र पदे वाक्ये च सम्बन्धः वर्तते इत्यत्र न्यायभाष्यकारम् उदाहरणत्वेन प्रमाणत्वेन निर्दिश्यते। तदुक्तं न्यायभाष्यकारेण इति। असौ सम्बन्धः न्यायभाष्यकारेण इति। समयज्ञानार्थं चेदं पदलक्षणायाः वाचो अन्वाख्यानं व्याकरणं। पदलक्षणायाः वाचः अन्वाख्यानं भवति व्याकरणं। पदलक्षणायाः वाचः अन्वाख्यानं। पदलक्षणायाः वाचः इत्युक्तौ प्रकृतिप्रत्ययविभागेन तयोः अर्थकल्पनया च प्रकृतिप्रत्ययविभागं कृत्वा तेषां प्रत्येकम् अर्थं च कल्पयित्वा पदस्य अन्वाख्यानं क्रियते वैयाकरणेन। पदस्य अन्वाख्यानं क्रियते वैयाकरणेन। अतः उक्तं पदलक्षणायाः वाचः अन्वाख्यानं व्याकरणमिति। पदलक्षणायाः वाचः अन्वाख्यानं व्याकरणं। पदस्य संस्कारः क्रियते वैयाकरणेन। कथं? प्रकृतिप्रत्ययविभागेन तदर्थबोधकत्वेन च। इदम् अन्यत्र तु अर्थलक्षणम्। अर्थलक्षणम् इत्यस्य मीमांसा न्याय इत्यादि दर्शनं। न्यायमीमांसादि अर्थलक्षणम्। अर्थलक्षणेन किं क्रियते? वाक्यलक्षणायाः अन्वाख्यानं। वाक्यलक्षणायाः अन्वाख्यानं भवति। वाक्यलक्षणं वाक्ये पदानि वर्तन्ते।
पदार्थज्ञानं विना वाक्यार्थज्ञानं न भवति। अतः वाक्यार्थज्ञानाय प्रथमं पदार्थज्ञानम् आवश्यकम् इत्यादि रीत्या वाक्यलक्षणायाः अन्वाख्यानं भवति। वाक्यार्थबोधजनकं भवति तर्कमीमांसादयः। तथा च पदलक्षणायाः वाचाः अन्वाख्यानं भवति व्याकरणं। प्रकृतिप्रत्ययविभागेन तेषाम् अर्थबोधकत्वेन च कल्पितार्थवत्वेन च पदलक्षणायाः अन्वाख्यानं भवति व्याकरणं। वाक्यलक्षणायाः अन्वाख्यानं भवति तर्कमीमांसादि। वाक्यलक्षणायाः अन्वाख्यानम् इत्यस्य वाक्यस्य बोधः केन प्रकारेण स्यात् तादृश अन्वाख्यानं भवति तर्कमीमांसादिभिः। इदं सर्वं किमर्थम्? इदं सर्वं समयज्ञानार्थं। समयज्ञानार्थं समयशब्दस्य सङ्केत इति अर्थः। सङ्केतज्ञानार्थमेव एतादृशम् अन्वाख्यानं भवति। सङ्केतज्ञानम् इदानीम् इतरेतर अध्यासः सङ्केतः इति व्याकरणशास्त्रे उक्तं। न्यायशास्त्रे तु अस्मात् शब्दादयमर्थो बोद्धव्यः इति सङ्केतः इत्युक्तं। तत्र सङ्केतः शक्तिः एक एव। अत्र तु सङ्केतम् इतरेतर अध्यासः इति च उक्तम्। अनेन पदेषु इव तद् पदेषु एवं वाक्येषु अपि ईश्वरसमयः स्पष्टमेव उक्तम्। ईश्वरसमयः इति तद् नैयायिक अभिप्रायेण उक्तं। पूर्वोक्तेन वाक्येन समयज्ञानार्थमित्यादि पूर्वोक्तेन वाक्येन ईश्वरेच्छा सङ्केतः। सः ईश्वरेच्छारूपसङ्केतः पदे वाक्ये च वर्तते इति। पदे वाक्ये च वर्तते इति नैयायिकानां मतम् उक्तं भवति। तस्मात् अत्र सिद्धान्तः उच्यते। तस्मात् इतरेतराध्यासः सङ्केतः तन्मूलकः सम्बन्धः तादात्म्यं वाच्यवाचकभावः शक्तिः इति वैयाकरणानां सिद्धान्तः इति सङ्घातार्थः। तत्र सङ्केतः इतरेतराध्यासरूपः इत्यत्र योगसूत्रमपि योगभाष्यमपि प्रमाणत्वेन उच्यते। सङ्केतस्तु पदपदार्थयोः इतरेतराध्यासरूपः स्मृत्यात्मको योऽयं शब्दः सोऽर्थः योऽर्थः सः शब्दः इति। स्मृत्यात्मक इत्यनेन ज्ञातस्यैव सङ्केतस्य शक्तिबोधकत्वं दर्शितं। तदुक्तं पातञ्जलभाष्ये इति। पातञ्जलभाष्यम् इत्यनेन अत्र योगभाष्यमेव उच्यते, न तु महाभाष्यं। पातञ्जलभाष्ये च एवम् उक्तं। किमुक्तं? सङ्केतस्तु पदपदार्थयोः इतरेतर अध्यासरूपः इति। सङ्केतस्तु पदपदार्थयोः इतरेतर अध्यासरूपः। पद अध्यासः अर्थे क्रियते, अर्थाध्यासः पदेपि क्रियते। अध्यासशब्दस्य अर्थः पूर्वमेव उक्तः। अन्यस्मिन् अन्यधर्मारोपः अध्यासः। तथा च पदत्वधर्मः अर्थे आरोप्यते, अर्थधर्मः पदत्वे आरोप्यते। अत एव उच्यते शब्द एव अर्थः, अर्थ एव शब्दः इति। अयमेव इतरेतर अध्यासः। इतरेतराध्यासः पदधर्मत्वम् अर्थे, अर्थधर्मत्वं पदे। अत एव उच्यते किमुच्यते? पद एव अर्थः, शब्द एव अर्थः, अर्थ एव शब्दः इति। तत्र स्मृत्यात्मकः इति च उक्तम्। इतरेतराध्यासरूपः स्मृत्यात्मकः। स्मृत्यात्मः इति वचनस्य किं प्रयोजनम् इति चेत् पूर्वं संस्कारः जातः, तस्य स्मरणमिदानीं वर्तते। तादृशस्य पुरुषस्यैव वाक्यार्थबोधः भवति अथवा शब्दार्थबोधः भवति, शाब्दबोधः भवति इति बोधनाय स्मृत्यात्मकः इति च उक्तम्। इदानीं च ईश्वरेच्छासङ्केतः इति नैयायिकैः उक्तं। तस्य निषेधः
पुनरपि क्रियते इदानीं निषिद्ध एव तथापि पुनरपि ईश्वरेच्छासङ्केतः इत्यस्य ईश्वरेच्छाशक्तिः इत्यस्य निषेधः क्रियते उक्त ईश्वरसङ्केते एव शक्तिरिति नैयायिकमतं न युक्तम् अर्थस्पष्टः उभययुक्तम् अयम् इच्छा अयम् एतच्छक्यः अत्र अस्य शक्तिः इत्यस्य सङ्केतस्य शक्तितः पार्थक्येन प्रसिद्धत्वात् अयम् एतच्छक्यः तद्वत् अत्र अस्य शक्तिः अस्मात् शब्दात् अयमर्थो बोधव्यः इति यद् उक्तं तदेव अत्र उच्यते अयम् एतद् शक्यः अयं पदार्थः खडरूपः पदार्थः अस्य शक्यः खडरूपपदस्य शक्यः अयम् अस्य शक्यः अस्य इत्यस्य खडरूप अस्य खडपदस्य शक्यं भवति किं शक्यं भवति खडरूपपदार्थः शक्यं भवति अयं खडरूपपदार्थः खडपदस्य शक्यं भवति द्वितीयं केन उक्तम् अत्र अस्य शक्तिः अत्र खडरूपे पदार्थे कम्बुग्रीवादिमत् पदार्थे अयं शक्तः खडपदः खडपदं शक्तं खडशब्दः शक्तः इति एवं नैयायिकेन द्विप्रकारकः ईश्वरसङ्केतः ईश्वरेच्छा उक्ता कीदृश अस्मात् शब्दात् अयमर्थो बोधव्यः इदं पदम् इममर्थं बोधयतु तदेव अत्र प्रकारान्तरेण उच्यते अयमस्य शक्यः अयं पदार्थः खडरूपः पदार्थः कम्बुग्रीवादिमान् पदार्थः अस्य शक्यः खडपदस्य खडशब्दस्य शक्यः अत्र अस्य शक्तिः अत्र खडरूपे पदार्थे अस्य शक्तिः खडपदस्य शक्तिः इति उभयप्रकारेण उक्तम् इदमेव अयमेव सङ्केतः तत्र सङ्केतश्च शक्तिपदखडितः भवति अत्र अस्य शक्तिः अयमस्य शक्यः इत्युभयत्रापि शक्तिपदखडितमेव भवति सङ्केतः यदि सङ्घात एव शक्तिः तर्हि सः सङ्केतः कथं न भवति शक्तिपदखडितो न भवति अत्र उभयत्रापि सङ्केतः उक्तः तस्मिन् सङ्केते शक्तिशब्दः अन्तर्भवति शक्यः शक्तः इति भेदेन शक्तिरूपः तत्र शक्तिशब्दः तत्र खडको भवति अन्तर्हितः भवति यदि सङ्केत एव शक्तिः तर्हि सङ्केतरूपे शक्तौ कस्य खडकत्वं न स्यात् शक्तिशब्दस्य खडकत्वं न स्यात् शक्तिरेव सङ्केतः तर्हि सङ्केतरूपे शक्तौ पुनः शक्तिशब्दस्य किं न स्यात् खडकत्वं न स्यात् स्वस्मिन् स्वं खडकत्वेन न भवति स्वस्मिन् आत्मनि स्वं खडकत्वेन न भवति अन्ये एव खडकत्वेन भवति एवं सङ्केते शक्तिः खडकत्वेन उच्यते इति कारणात् शक्तिः सङ्केतो न भवति सङ्केतात् भिन्नं भवति शक्तिः अतः ईश्वरेच्छा न शक्तिः इति पूर्वं नियामकत्वभावात् सम्बन्धनियामकत्वभावात् सम्बन्धत्वं नास्ति सम्बन्धत्वं नास्ति इत्यतः शक्तिरपि नास्ति इति पूर्वमुक्तम् इदानीं कारणान्तरम् उच्यते शक्तिशब्दखडितो भवति सङ्केतः स्वस्मिन् स्वं खडकतया न अन्वेति अतः शक्तेः पृथक् भवति सङ्केतः इति तत्र अत एव न्यायवाचस्पत्ये उक्तं सर्गादिभुवं महर्षिदेवतानाम् ईश्वरेण साक्षादेव कृतः सङ्केतः तद्व्यवहाराच्च अस्मदादीनामपि सुग्रहः सङ्केतः इति इच्छा सङ्केतमात्रम् ईश्वरेच्छा सङ्केतमात्रं न तु सम्बन्धः न शक्तिः इति अनेन प्रतिपाद्यते सृष्ट्यादौ सृष्टिकाले महर्षीणां देवतानां च
ഈശ്വരേണ സ്വയം സങ്കേതോ ദത്തഃ. കീദൃശസങ്കേതः? अस्मात् शब्दादयमर्थो बोद्धव्यः. इति रूपः इदं पदम् इममर्थं बोधयतु इत्यादिरूपसङ्केताः सृष्ट्यादौ महर्षीणां देवतानां च ईश्वरेणैव दत्तं. तदनन्तरं महर्षीणां देवतानां च व्यवहारात् अन्यथापि वक्तुं शक्यते. देवतानां साक्षात् ईश्वरात् लब्धा. देवतानां व्यवहारात् महर्षिभिः लब्धा. महर्षिणां व्यवहारात् अस्मदादिभिः किं लब्धम्? अयं सङ्केतः अस्मात् शब्दादयमर्थो बोद्धव्यः इति सङ्केतः लब्धः. तथा च अनेन वाक्येन किं व्यक्तं भवति? ईश्वरेच्छा सङ्केत एवेति व्यक्तं भवति. सर्गादौ ईश्वरेच्छा आसीत्. ईश्वरेण स्वयं ईश्वरेच्छा देवताभ्यः दत्ता. देवताभिः ऋषिभ्यः दत्ता. ऋषीणां व्यवहारात् अस्मदादिभिः किं कस्य ग्रहणं भवति? सङ्केतस्य ग्रहणं भवति. तथा च सङ्केतमात्रं भवति. ईश्वरेच्छा न सम्बन्धो भवति, नापि शक्तिः भवति इति. तस्य इदानीं सङ्केतस्य इतरेतर अध्यासरूपः सङ्केतः इत्युक्तम्. इतरेतर अध्यासरूपः सङ्केतः. तदनन्तरं तेन गम्यमानं तादात्म्यं सम्बन्धः वाच्यवाचकभावः शक्तिः इत्युक्तं. सङ्केतस्य कार्यमुच्यते. तस्य च तादात्म्यस्य निरूपकत्वेन विवक्षितो अर्थः शक्यः. आश्रयत्वेन विवक्षितः शब्दः शक्तः इति. इदं सर्वेषां ज्ञायते एव. तस्य तादात्म्यस्य निरूपकत्वरूपेण खडशब्दः तत्र निरूपकः. ततः शब्दरूपेण यद् वर्तते सः शक्तः. अर्थरूपेण यद् वर्तते तद् शक्यम्. अर्थरूपेण यद् वर्तते तस्य च तादात्म्यस्य निरूपकत्वेन विवक्षितो अर्थः. अयं खडशब्दः. खडशब्दनिरूपकत्वेन वर्तमानः अर्थः भवति खडपदार्थः. अतः खडपदार्थः शक्यः. खडपदं वर्तते. खडपदे किं वर्तते? सङ्केतः तत्र वर्तते. परस्पर अध्यासरूपः सङ्केतः तत्र वर्तते. तेन सङ्केतेन निरूप्यमाणः अर्थः खडरूपः पदार्थः कम्बुग्रीवादिमत् पदार्थः सः किं भवति? शक्यः भवति. तद्वत् शक्यः भवति. आश्रयत्वेन विवक्षितः शब्दः शक्तः इति. आश्रयत्वेन विवक्षितः सङ्केतस्य आश्रयत्वेन विवक्षितः खडपदार्थः कुत्र वर्तते? खडपदार्थः अभेदस्वीकारे खडपदे वर्तते. खडपदस्य शक्तिः कुत्र वर्तते? खडपदार्थे वर्तते. तथा च आश्रयत्वं खडपदस्य शक्तिः खडपदार्थे वर्तते. तथा च खडपदार्थरूपबोधे आश्रयत्वेन वर्तते खडपदं विना खडपदाश्रयत्वं विना पदार्थस्य बोधः न जायते. एवम् आश्रयत्वेन वर्तमानः शब्दः निरूपकत्वेन वर्तमानः शक्यः इति शक्तपदयोः अर्थभेदः. इदानीं शब्दयार्थयोः तादात्म्यमेव सम्बन्धः इत्यत्र बहूनि उदाहरणानि उच्यन्ते. शब्दार्थयोः तादात्म्यमेव सम्बन्धः इत्यत्र उदाहरणानि उच्यते. तत्र हि
ശ്ലോകം അശൃണോത് അർത്ഥം ശൃണോമി ഇത്യുച്യത്തെ. ശ്ലോകം അശൃണോത് മയാ ശ്ലോകം അശൃണോത് ഇദാനീം തു അർത്ഥം ശൃണോമി ഇത്യുച്യത്തെ. കുത്ര ശൃണോതി ഇത്യുച്യത്തെ? ശാബ്ദജ്ഞാനമേവ ശ്രവണേന ജായത്തെ. ശ്രവണേന ശ്രവണം ഇതി ശാബ്ദജ്ഞാനമേവ ജായത്തെ. അർത്ഥസ്യ തു കിം നാസ്തി പദാർത്ഥസ്യ. അർത്ഥശബ്ദേന സർവത്ര പദാർത്ഥ ഏവ ഉച്യത്തെ. പദാർത്ഥസ്യ കിം നാസ്തി ശ്രാവണപ്രത്യക്ഷः പ്രത്യക്ഷः നാസ്തി ന ഭവതി. ശ്രാവണപ്രത്യക്ഷः ന ഭവതി. ശ്രവണം ന ഭവതി. കസ്യ ശ്രവണം ന ഭവതി? പദാർത്ഥസ്യ വസ്തുനഃ ശ്രവണം ന ഭവതി. പരന്തു കിം ഉച്യത്തെ? അർത്ഥം ശൃണോമി ഇത്യുച്യത്തെ. തഥാ അർത്ഥം ശൃണോമി ഇത്യുക്തെ യഃ ശബ്ദഃ സ ഏവ അർത്ഥഃ. അതः ശബ്ദസ്യ ശ്രവണം ഭവതി അർത്ഥസ്യാപി ശ്രവണം ഭവതി. ശബ്ദാർത്ഥയോः താദാത്മ്യः ശബ്ദാർത്ഥയോः താദാത്മ്യാത് യഃ ശബ്ദः സ ഏവ അർത്ഥഃ. ശബ്ദः ശ്രുതः ഇദാനീം അർത്ഥം ശൃണോമി. ശ്ലോകः ശ്രുതः ഇദാനീം അർത്ഥം ശൃണോമി ഇതി വ്യവഹാരः യുക്തः ഭവതി. തദ്വദേവ ഉച്യത്തെ അർത്ഥം വദതി ഇതി. വധുധാതോः ഉച്ചാരണരൂപः അർത്ഥः. ഉച്ചാരണം കസ്യൈവ ഭവതി? ശബ്ദസ്യൈവ ഭവതി. തഥാ ച അർത്ഥസ്യ വധുധാതുന നിർദ്ദേശः कर्तुं न शक्यते. अर्थं वदति इति वक्तुं न शक्यते. यदि अर्थं वदति इत्युच्यते तर्हि अर्थः शब्दश्च अभिन्नः. तादात्म्यं तत्र सम्बन्धः वर्तते. शब्दाद् अभिन्न एव अर्थः, अर्थाद् अभिन्न एव सम्बन्धः. अत एव किमुच्यते? अर्थं शृणोमि, अर्थं वदति इत्यादि उच्यते. तद्वदेव ओम् इत्येकाक्षरं ब्रह्म इत्युच्यते. ओम् इत्येकाक्षरं ब्रह्म, ब्रह्म पदार्थः. ओम् इति एकाक्षरं शब्दः. ओम् इत्येकाक्षरं ब्रह्म इत्युक्तौ ओम् इति एकाक्षरात् अभिन्नं भवति ब्रह्म. तत्तादात्म्यापन्नः भवति ब्रह्म इति बोधो जायते. शब्दाद् ओङ्काराद् अभिन्नं भवति ब्रह्म इति बोधः जायते. शब्दार्थयोः तादात्म्यभावे ब्रह्मपदार्थः ओम् इत्येतद् शब्दः तयोः तादात्म्यभावे तादात्म्यरूपसम्बन्धभावे किं वक्तुं न शक्यते? ओम् इत्येकाक्षरमेव ब्रह्म तद् अभिन्नं भवति इति वक्तुं न शक्यते. तद्वदेव उच्यते रामेति द्वक्षरं नाम मानभङ्गपिनाकिनः इति च. रामेति द्वक्षरं नाम द्वक्षरखडितं राम इति नाम पिनाकिनः मानभङ्गः इति. राम इति नाम्नः शब्दस्य राम इति शब्द अक्षरयोः किं नास्ति? अस्य पिनाकिनः मानभङ्गत्वे न किमपि प्रमाणं नास्ति. किन्तु अत्र रामशब्देन किं गृह्यते? रामरूपव्यक्तिः गृह्यते. रामः रामव्यक्तिः पिनाकिनः मानभङ्गः. रामः व्यक्तिः पिनाकिनः शिवस्य मानभङ्गाय भवति, न तु शब्दः. अत्र तु शब्दः इति उच्यते. रामो नाम द्वक्षरम् इत्युच्यते. तथा च रामो नाम द्वक्षरं रामरूपव्यक्तेः अभिन्नं भवति. शब्दार्थयोः तादात्म्यसम्बन्धात् रामशब्दः रामव्यक्तिः च अभिन्नः एव भवति इत्यतः रामेति द्वक्षरनाम मानभङ्गपिनाकिनः इत्युच्यते. एवं श्रुतीनाम् उदाहरणं दत्तम्. इदानीं स्मृतेः उदाहरणत्वमुच्यते. वृत्तिरादेच इति व्याकरणसूत्रम्. वृत्तिरादैच इत्युच्यते व्याकरणस्मृतिशास्त्रं. तत्र वृत्तिरादैच इत्युच्यते. वृत्तिः आदैच वृत्त्यभिन्न संज्ञासूत्रमिदम्. अतः च
വൃത്യഭിന്നാഃ ആദൈചഃ. വൃത്യഭിന്നാഃ ആകാര ഇകാര ഔകാരാः ഇത്യുച്യത്തെ. ആകാര ഇകാര ഔകാരാः ऐचः पदार्थः भवन्ति. पदार्थः इत्युक्तौ अस्माभिः कदाचित् उच्यते शब्द एव इति. शब्द एव, आकार इकार औकारः शब्द एव, परन्तु वृत्तिशब्दद्वारा तेषां किमस्ति, पदार्थत्वम् अस्ति. वृत्तिः इति संज्ञा, तया संज्ञया कः पदार्थः उच्यते, के पदार्थाः उच्यन्ते इति चेत् आकार इकार औकाराः उच्यन्ते. तथा च आकार इकार औकाराः पदार्थाः एव भवन्ति. वृत्तिः इति शब्दः च भवन्ति. तत्र अस्माकं कीदृशज्ञानं जायते, वृत्त्यभिन्नाः आदैचः. वृत्त्यभिन्नाः आदैचः, वृत्तिरेव भवति आकार इकार औकारः. अत एव वृत्तिः स्यात् इत्युक्ते आकारः प्रयुज्यते. वृत्तिः स्यात् इत्युक्ते ऐकारः प्रयुज्यते. कुतः, वृत्तिशब्दभिन्नः भवति ऐकारः, तथैव भवति औकारः. एवं व्याकरणस्मृत्यापि किं ज्ञायते, शब्दार्थयोः तादात्म्यसम्बन्धत्वम् अस्ति इति गम्यते. इदानीं वाच्यं वाचकं च अस्माभिरुक्तं. शब्दविषये यः शब्दः अर्थबोधं जनयति सः वाचकः. यद् अर्थं जनयति सः वाच्यः इति. इदानीम् अस्माकं कः वाचकः कः वाच्यः इति बोधमिदानीं वर्तते. शब्दार्थयोः तादात्म्ये उक्ते तु शब्दार्थयोः तादात्म्यः शब्दः सम्बन्धः इत्युक्तौ तु शब्द एव अर्थः, अर्थ एव शब्दः. तथा च शब्दस्य वाचकत्वम् अर्थस्य वाच्यत्वम् इति यद् अस्माभिः गृहीतं तद् अनुपपन्नं स्यात्. शब्दः वाचकः, तदर्थः, तेन बोध्यः अर्थः वाचकः, बोध्यः अर्थः वाच्यः, बोधकः शब्दः वाचकः इति. वाचकशब्दस्य अर्थः वाच्यशब्दस्य अर्थश्च अस्माभिः गृहीतः. इदानीं तु उच्यते तादात्म्यं तत्र सम्बन्धः. कुत्र, पदपदार्थयोः तादात्म्यं सम्बन्धः इत्युच्यते. यदि पदपदार्थयोः तादात्म्यं सम्बन्धः तर्हि पदस्य वाचकत्वम् अर्थस्य वाच्यत्वं च वक्तुं न शक्यते. कुतः, अर्थ एव पदं, पद एव अर्थः. ततः इदं वाच्यम्, अयं वाचकः इत्यादिरूपेण प्रयोगः न स्यात् इति चेत् तत्र उच्यते तादात्म्यं च तद्भिन्नत्वे सति तत्सदृशः इति. तादात्म्यं तद्भिन्नत्वे सति तत्सदृशः. अध्यस्तः इत्युक्तं, तादात्म्यम् अध्यासमूलकः इत्युक्तम्. अध्यासं नाम तद् वस्तुत्व आरोप एव अध्यासः. तदेव उक्तं तदभावे तादात्म्यं च तद्भिन्नत्वे सति तद् सदृशत्वम्. अदेव तदभिन्नत्वं. तदभिन्नत्वे सति तदभिन्नत्वम् अध्यासः. तद्भिन्नत्वे सति तत्सदृशः. तादात्म्यं च तद्भिन्नत्वे सति तत्सदृशः. एवं च भेद अभेद समनियतं भवति तादात्म्यं. भेद अभेद समनियतं भवति. यत्र भेदः तत्र अभेदोऽपि वर्तते इति भेद अभेद समनियतं भवति. कथं, यत्र भेदः तत्र अभेदोऽपि वर्तते इति कथं वक्तुं शक्यते. तमः प्रकाशश्च किं वा युगवत् तिष्ठति. रात्रिः दिवा च कथम् एकत्वेन तिष्ठति इति संशयः स्यात्. अतः उच्यते आरोपितमेव, अभेदत्वम् आरोपितमेव. वस्तुतस्तु तत्र किं वर्तते, भेद एव वर्तते. वस्तुतः शब्दार्थयोः भेद एव वर्तते, किन्तु अभेदत्वं तत्र आरोप्यते.
अतः आरोपमूलकः एव अभेदत्वम् इत्यतः पूर्वोक्तदोषः नास्ति। अस्माभिः ज्ञायते, किं ज्ञायते? शब्दः अर्थात् भिन्नः इति ज्ञायते। तथापि तत्र किम् आरोप्यते? शब्दे अर्थत्वम्, अर्थे शब्दत्वं च आरोप्यते। एवं च तत्र आरोपेण एव अभेदत्वं वस्तुतः भेद एव वर्तते इत्यतः पूर्वोक्तदोषः नास्ति। इदानीम् अपरः दोषः नैयायिकैः आरोप्यते। यत्तु तार्किकाः शब्दार्थयोः तादात्म्यस्वीकारे मधुशब्द उच्चारणे मुखे माधुर्यरस आस्वादापत्तिः, वह्निशब्दोच्चारणे मुखे दाहापत्तिः इत्याहुः। नैयायिकैः एवमुच्यते। शब्दार्थयोः तादात्म्यः सम्बन्धः। एवं सम्बन्धस्वीकारे यः शब्दः स एव अर्थः इत्युक्तम्। यदि यः शब्दः स एव अर्थः तर्हि मधुशब्दः मधुपदार्थोऽपि भवति। मधुशब्दः मधुपदार्थः भवति। मधुपदार्थभक्षणे तत्र आस्ये माधुर्यरस आस्वादः वर्तते। मधुपदार्थभक्षणे आस्ये किं वर्तते? मधुररस आस्वादः वर्तते। मधुपदार्थः मधुशब्दात् अभिन्नः। अतः मधुशब्द उच्चारणे तत्र आस्ये किं स्यात्? माधुर्यरसापत्तिः स्यात् इति। मधुशब्दः मधुपदार्थात् अभिन्नः भवति। मधुपदार्थ एव भवति मधुशब्दः। मधुपदार्थे भक्षिते अस्माकम् आस्ये माधुर्यरसं जायते। तद्वत् मधुशब्दे उच्चारितेपि अस्माकम् आस्ये किं स्यात्? माधुर्यरस आपत्तिः स्यात्। पूर्वत्र इष्टः, अत्र तु आपत्तिः। मधुशब्दोच्चारिते आस्ये मधुरत्व आपत्तिः दोषः। एवम् अग्निशब्दस्य दाहकत्वं वर्तते। अग्निना सह सम्बन्धे दाहः स्यात्। शब्दार्थयोः तादात्म्ये यः अग्निपदार्थः स एव अग्निशब्दः, यः अग्निशब्दः स एव अग्निपदार्थः। एवं च यथा अग्निना सह स्पर्शे दाहः स्यात्, तद्वत् अग्निशब्द उच्चारणे आस्ये दाहापत्तिः स्यात् इति नैयायिकैः कश्चन दोषः अत्र उच्यते। सम्बन्धः शब्दार्थयोः तादात्म्यं सम्बन्धः, तथा च शब्द एव अर्थः, अर्थ एव शब्दः इति स्वीकृते मधुशब्द एव मधुरपदार्थः स्यात्, मधुपदार्थः स्यात्, मधुपदार्थ एव मधुशब्दः स्यात्, अग्निपदार्थ एव अग्निः स्यात्, अग्निशब्दः स्यात्, अग्निशब्द एव अग्निपदार्थः स्यात्। एवं चेत् मधुभक्षणे यथा मधुररस आस्वादः तद्वत् मधुशब्द उच्चारणेपि मधुरस आस्वादः स्यात्। यथा अग्निना सह सम्पर्के दाहापत्तिः तद्वत् अग्निशब्द उच्चारणे अस्माकं मुखे दाहापत्तिः इति दोषः वर्तते खलु। अतः किं वक्तुं न शक्यते? शब्दार्थयोः तादात्म्यं शक्तिः इति वक्तुं न शक्यते इति नैयायिकैः उच्यते। तन्न इति तत्समाधानम् उच्यते। तन्न भेदाभेदयोः परिकल्पितत्वात्, अभेदयोः कल्पितत्वात्, भेदवत्वे सति अभेदत्वम् इत्युक्तं। न केवलम् अभिन्नत्वं, शब्दः अर्थात् अभिन्नः, अर्थः शब्दात् अभिन्नः इति न केवलम् उक्तं। किं तर्हि? शब्दात् अर्थः अभिन्नः, तत्र अभिन्नत्वम् आरोपितं, भेदत्वं तु वस्तुतः वर्तते। अतः मधुपदार्थस्य मधुरस्य च भेदत्वं साक्षात् वर्तते।
അഭേദത്വം തു കൽപ്പിതമേവ ആരോപിതം ഏവ. ആരോപിതപദാർത്ഥസ്യ കിം ന സ്യാത് മധുരരസാസ്വാദകത്വം വാ ദാഹകത്വം വാ ന സ്യാത്. ആരോപിതപദാർത്ഥസ്യ ദാഹകത്വം ന സ്യാത്. തദ്വത് മധുരബോധകത്വമപി മധുരാസ്വാദകത്വമപി ന സ്യാത്. തത്ര ഉദാഹരണം വക്തും ശക്യത്തെ. ഗംഗായാം ഘോഷः इत्युच्यते. गंगायां जलप्रवाहे घोषो न भवति इत्यतः अस्माभिः गंगातीरे लक्षणा स्वीकृता. तथा च गंगातीरे गंगाशब्दस्य लक्षणा तत्र घोषः इत्युच्यते. परन्तु गंगायां गंगाशब्दे गंगातीरे लक्षणा स्वीकारेपि गंगायां यथा स्नानादिकं कर्तुं शक्यते तद्वत् गंगातीरे स्नानादिकं कर्तुं न शक्यते. तद्वदेव अत्र मधुशब्दोच्चारणे यदि आस्ये माधुर्यप्रतीतिः स्यात् माधुर्यरसप्रतीतिः स्यात् तर्हि तीरे गंगात्वे उक्ते तीरेपि किं कर्तुं शक्यं स्नानादिकं कर्तुं शक्यं. तत्र तथा न दृश्यते. यद्यपि गंगातीरे गंगात्वम् आरोप्यते. आरोपस्य अर्थ उच्यते. गंगातीरे गंगात्वम् आरोप्यते. एवम् आरोपितगंगात्वपदार्थे तीरे स्नानादिकं कर्तुं न शक्यते. एवमत्रापि आरोपित अभेदरूप मधुशब्दे किं नास्ति माधुर्यप्रतीतिः नास्ति. अभेदत्वं किं भवति अभेदत्वम् आरोपितं भवति न वस्तुतः अभेदत्वम्. अतः तत्र आरोपितमेव शब्दार्थयोः तादात्म्यम् आरोपितमेव इत्यतः आरोपितस्य पदार्थस्य दाहकत्वशक्तिः नास्ति. किं नास्ति माधुर्यरस आस्वादकत्वशक्तिरपि नास्ति. एवं च अस्मिन् शक्तिप्रकरणे किम् अस्माभिरुक्तम् अस्मात् शब्दादयमर्थो बोद्धव्यः इति ईश्वरेच्छा शक्तिः. इदं पदम् इमम् अर्थं बोधयतु इति ईश्वरेच्छा शक्तिः इति च नैयायिकैः उक्तम्. तत्र शब्दप्रकारक अर्थविशेष्यक शब्दबोधः अर्थप्रकारक शब्दविशेषिक च शब्दबोधः इति च द्विप्रकारेण उक्तम्. वैयाकरणमते तु तत्र ईश्वरेच्छायाः सम्बन्धत्वमेव नास्ति इत्यतः तस्य शक्तित्वं वक्तुं न शक्यते. सम्बन्धत्वे शक्त्येव शक्तित्वं वक्तुं शक्यते. ईश्वरेच्छायाः सम्बन्धत्वं नास्ति. अतः तस्य शक्तित्वमपि नास्ति. कुतः सम्बन्धत्वं नास्ति विशिष्टरूप बुद्धिजनकत्व अभावात्. अयम् ईश्वरेच्छा शब्दः अर्थः च परस्परं शब्दः अर्थः च अत्र ईश्वरेच्छायाः विषयिणौ तयोः परस्परं शब्दः इच्छावान् इति वा अर्थः इच्छावान् इति वा वक्तुं शक्यते. शब्दं प्रति अर्थः इच्छावान् अर्थं प्रति शब्दः इच्छावान् इति वक्तुं न शक्यते. अतः ईश्वरेच्छायाः पृथक् तादात्म्यं सम्बन्धः इति अस्माभिः वैयाकरणैः स्वीकृतः. तादात्म्ये स्वीकृते च उभयसम्बन्धवान् उभयः इति वक्तुं शक्यते. अर्थसम्बन्धवान् शब्दः शब्दसम्बन्धवान् अर्थः इति च वक्तुं शक्यते. तथा च नैयायिकानां मते ईश्वरेच्छासङ्केतः सम्बन्धः शक्तिः च वर्तते. अस्माकं मते तु सङ्केतः इतरेतर अध्यासः सङ्केतः तादात्म्यं सम्बन्धः वाच्यवाचकभावः शक्तिः इति च स्वीकृतं वर्तते. तत्र शब्दार्थयोः अभेदत्वे स्वीकृते शब्दार्थयोः तादात्म्यत्वे स्वीकृते शब्दः वाचकः अर्थः वाच्यः इति नियमस्य भङ्गः स्यात् इति चेत् नास्ति. कुतः
तत्र अभेदः आरोपितत्वमेव। वस्तुतः किं तत्र वर्तते? वस्तुतः तत्र शब्दार्थयोः भेद एव वर्तते। अत एव शब्दार्थयोः वस्तुतः भेद एव वर्तते। तादात्म्यं तु आरोपितमेव अध्यासादेव इत्याद एव मधुशब्दोच्चारणे आस्ये माधुर्यरसास्वादः न भवति। अग्निशब्दोच्चारणे च आस्यस्य मुखस्य दाहापत्तिरपि नास्ति, न कोऽपि दोषः अत्र वर्तते। एवञ्च तादात्म्यं सम्बन्धः इति स्वीकारे कस्यापि दोषस्य अभावात् वैयाकरणानां कः सिद्धान्तः? वाच्यवाचकभावः शक्तिः, तादात्म्यं सम्बन्धः, इतरेतराध्यासः सङ्केतः इति। अत्र इदमपि वक्तुं शक्यते। लघुमञ्जूषायां तादात्म्यसम्बन्धः इत्युक्तं। तादात्म्येन शक्तिः गृह्यते इत्यतः शक्तिग्रहणे कारणं भवति तादात्म्यम् इत्यतः तादात्म्यस्यापि शक्तित्वम् अस्ति। कुत्रचित् अस्माभिः एवं व्यवह्रियते तादात्म्यशक्तिः इति। कुतः तादात्म्यशक्तिः इत्युच्यते? तादात्म्यं शक्तिग्राहकं भवति। अतः तादात्म्यस्यापि केन व्यवहारः भवति? शक्तिशब्देन व्यवहारः भवति। तत्र च यद्यपि तादात्म्यस्य शक्तिशब्देन व्यवहारः भवति, सः व्यवहारः भाक्तः इति तत्र व्याख्याने उच्यते। भाक्त एव, न तु वस्तुतः। वस्तुतः तादात्म्यं न शक्तिः, तादात्म्यग्राहकं भवति इत्यतः कदाचित् शक्तिशब्देन कोऽपि व्यवह्रियते, तादात्म्यमपि व्यवह्रियते इति शक्तिग्रहणमधिकृत्य सर्वं सुस्थं भवति।